राग जी भक्त मेव मन घम ब्रह्म स्वरूपम मुदा वंदे यज्ञ पुरुष दास चरणम प्रमुखं महंत गुणिनं मोक्षाय भक्त्या सदा प्रार्थन सत्संग हेतुना प्रतिवासरं सुंदरं मंदिरं स्थाप्यं सर्वैः सत्संगिभिर्गृहे प्रस्थाप्यौ विधिवत् तस्मिन्नक्षर पुरुषोत्तमौ गुरवश्च गुणातीता भक्त्या परंपरागताः प्रातः प्रतिदिनं सायं सर्वैः सत्संगिभिर्जनैः आरार्तिक्यं विधातव्यं सस्तुतिगृहमन्दिरे उच्चैः स्वरैर्जय स्वामिनारायणेति भक्तितः सतालिवादनं गेयं स्थिरेण चेतसा तदा यैव रसवती पक्वा मन्दिरे तां निवेदयेत् उच्चार्य प्रार्थनं भक्त्या ततः प्रसादितं जमेत् हरये नर्प्यनग्राह्यमन्नफलजलादिकं शुद्धौ शङ्कितमन्नादिनाद्यान्नेशे निवेदयेत् कीर्तनं वा जपं कुर्यात् स्मृत्यादि वा यथा रुचि गृहमन्दिरमास्थाय भावतः स्थिरचेतसा सम्भूय प्रत्यहं कार्या गृहसभा गृहस्थितैः कर्तव्यं भजनं गोष्ठी शास्त्रपाठादि तत्र च शुद्धोपासन भक्तिं हि पोषयितुं च रक्षितुं भक्तिं मंदिर निर्माण रूपं प्रावर्तयद्धरिः तथैवाज्ञापयामास सेवार्थं हरिणा सह तस्य चोत्तम भक्तस्य तस्यैवाक्षरस्य च वर्तत उत्तमो भक्तो ब्रह्म भगवतोक्षरं नित्यं मायापरं नित्यं हरिसेवारतं यतः मन्दिराणां हि निर्माणं तदाज्ञामनुसृत्य च दिव्यानां क्रियते भक्त्या सर्वकल्याणहेतुना पुरुषोत्तममूर्त्या तद्मध्यखण्डे यथाविधि सहितं स्थाप्यते मूर्तिरक्षरस्यापि ब्रह्मणः एवमेव गृहाद्येषु कृतेषु मन्दिरेष्वपि मध्ये प्रस्थाप्यते नित्यं साक्षरः पुरुषोत्तमः प्रातः सायं यथा कालं सर्वसत्सङ्गिभिर्जनैः निकटं मन्दिरं गम्यं भक्त्या दर्शाय प्रत्यहं यथा स्वधर्मरक्षा स्यात् तथैव वस्त्रधारणं सत्सङ्गिनरनारीभिः करणीयं हि सर्वदा सत्सङ्गदृढतार्थं हि सभार्थमन्तिके स्थितं
गन्तव्यं प्रति सप्ताहं मन्दिरं वापि मण्डलं।